सर्वेभ्यः व्योमसंस्कृतपाठशालायाः लघुसिद्धान्तकौमुदी द्वितीयभागे सप्तमाध्यायस्य दशमः पाठः अद्य वयम् इदं शब्दस्य प्रथमा द्वितीया विभक्त्यन्तरूपाणि कथं सिद्ध्यन्ति इति पश्यामः येनाक्षरसमाम्नायमधिगम्यमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम् नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय मकारान्तः सर्वनामसम्यकः शब्दः तत्र सर्वविश्व उभ इत्यत्र त्यद् तद् यद् एतद् इदम् तत्र त्यद् इत्यारभ्य त्यदादिगणः सर्वनामगणस्य सर्वादिगणस्य अन्तर्गणः अस्ति तत्र इदं शब्दः अपि पठितः अस्ति <स्थी>। अतः अयं त्यदादिगणे विद्यमानः सर्वनामसम्यकः शब्दः व्युत्पत्तिं यदि पश्यामः अयमपि वस्तुतः अव्युत्पन्नः एव शब्दः

इदं शब्दः अधस् शब्दः तद् शब्दः एतद् शब्दः इति वस्तुतः एषु दिनेषु व्यवहारे सामान्यतः वयम् एतद् तद् उभयोरेव प्रयोगं कुर्मः किन्तु काव्यादिषु यदा पश्यामः तदा वस्तुतः इदम् अधस् तयोः प्रयोगः अपि बाहुल्येन दृश्यते तत्र एषा कारिका एतेषां चतुर्णामपि अर्थभे भेदं बोधयति इदमस्तु सन्निकृष्टे चैतदो रूपम् अधसस्तु विप्रकृष्टे तदिति परोक्षे विजानीयात् इति कारिका अत्रैव इदमः प्रत्यक्षगतौ इत्यपि पाठान्तरं विद्यते अस्य कः अर्थः इति आदौ पश्यामः इदमः सन्निकृष्टे अथवा इदमः प्रत्यक्षगतौ साक्षादिदानीम् अहम् अस्मि मम पुरतः कश्चित् विद्यते समीपे एव सन्निकृष्टं नाम समीपं समीपे एव कश्चिदस्ति चेत् तत्र अयम् इति व्यवहारः भवति अहमत्र तिष्ठामि मम पुरतः कश्चित् स्थित्वा किञ्चित् दूरे स्थित्वा भाषते चेत् सः अयम् इति इदं शब्देन व्यवहर्तुं शक्यः अयम् इयम् इदं लिङ्गत्रयेऽपि भवति तर्हि एतत इति किम इति चे समीपतर वर्ति अत्यंतम समीपे सामान्यतः वयम यदा अस्तित्व भाषामहे किञ्चित तत्र अंतरं भवति तत्रापि इदं शब्दस्य प्रयोगः भवति प्रत्यक्षं यः अस्ति तस्य व्यवहारे तेन सह व्यवहारे अयम् इति भवति समीपतरः अत्यंतं पार्श्वेव कश्चित् तिष्ठति चेत तस्य विषये एतद् शब्दस्य प्रयोगः भवति एषः इति अतः अयम् एषः इति उभौ अपि मम प्रत्यक्षौ एव भवतः समीपे एव भवतः अत्यन्तं समीपे अस्ति चेत् एतत् शब्देन व्यवहारः अस्ति चेत् तत्र अयम् इति इदं शब्देन व्यवहारः ಅಧಸ ವಿಕೃಷ್ಟೇ ಅಧಃ ಶಬ್ಸ ಅಮೂ ಅಮೀ ತಯೋಗ ವಿಪ್ರಷ್ಟೇ ವಿಪ್ರಷ್ಟೇ ನಮ್ಮ ದೂರೆ ಇರ್ಥ ದೂರೆ ಕಷ್ಟಿ ಅಹ್ ಅಮ ಗೃಹ ತಿರ್ಗಸ ಕಷ್ಟಿತ್ ಆಗತಿ ಚೇತ ವ್ಯವಹ್ರಿಯುತ್ತ तत्र सूर्यस्य विषये अपि वे वैदिकमन्त्रेषु बहुत्र असौ वै तपन् अपामायतनम् इत्यादिषु असौ सूर्यः साक्षात् द्रष्टुं शक्यते प्रत्यक्षः अस्ति किन्तु दूरे अस्ति ता, तादृशे यत्र वयं द्रष्टुं शक्नुमः किन्तु दूरे अस्ति तदा अधशब्दस्य प्रयोगः असौ इत्येव भवति तद् शब्दस्य तर्हि किम् इति तदिति परोक्षे विजानिः हाँ, परोक्षं नाम साक्षात मम पुरतः नास्ति मम बुद्धौ अस्ति कस्यचित विषये मया उच्यते यः अत्र न विद्यते हु इज नॉट डायरेक्टली प्रेजेंट इन द सराउंडिंग और इन द विसिनिटी तस्य विषये एव तच्चब्दस्य प्रयोगः इदमह सन्निकृष्टे अथवा इदमह प्रत्यक्षगतौ समीपतरवरतिच एतदह रूपम अदसस्तु विप्रकृष्टे तदिति परोक्षे विजानियात इति कारिकार्थः सर्वत्र इदमनुश्र्रियते वा इति चेत प्रायः न सो so, काव्यानि अपि यदा पश्यामः तत्र अदस् शब्दस्य प्रयोगः क्रियते किन्तु तच्छब्दस्य अपि प्रयोगः प्रत्यक्षे क्रीय से दिस्ज नॉट् ए वाटर टईट् डिस्टिंगशन इवन इन और कव्यज वेदस्त विशिष्य वेदेश असौ इदमो बहुधा प्रयोग दृश्यते अतः साम कि समीपे यहाँ अस्ति तुषे इद् एतद् उभयो प्रयोग दूरे यद्विद्यते अस्य विषये अदस् तद् उभयोः प्रयोगः इति सामान्यतः दृश्यते यद्यपि कारिकया तत्र सूक्ष्मार्थः बोध्यते बहुषु प्रसंगेषु सः अर्थः अन्वियत् कदाचित् तु व्यभिचारः अपि भवति सो दैट फोरफोल्ड डिस्टिंक्शन मे नॉट बी वेरी स्ट्रिक्टली ऑब्जर्व्ड इट इज स्टिल देयर तत्र अध्ययनं अपि कर्तव्यं काव्यानां अनया दृष्ट्या कुत्र कुत्र प्रयोग कृत क्नचिद्ययन कर्त शे किचि तू दृष्टमस्त शब्द सेभयो प्रयोग दूरे विद्यमी तो इद्मे एक सो दट डिस्टिंगशन एटीस्ट इज देर सो एप्रॉक्सीमेटी तस्र यूज सिमस्लिड इद्द आर्यूज अग्रे गाँपि पशा इदमो महति सूत्रमस्त सप्तमाध्या शोत्तर अष्टम सूत्र इदमी षी इदम शब्द से महति प्रथमा मकारादेश प्रत्यय पर अंगाधिककार अस्त විටි සූත්‍රමස්ති මකාරාදේශ විටීඇත, කස්්‍ය මකාරහභවති ඉතිචේත්, මකාරස්්‍යස්ථානයේ මකාරහභවතිී. ඉදමහා ම ඒකාලාදේශහස්ති අලෝන්ති්‍යස්්‍යය ති්‍යනේන අන්ති්‍යස්්‍යය මකාරශ්‍යස්ථානයේ, මකාරාදේශභවති සුප්‍ර්‍යගේ පරේ.මකාරසය මකාරහඒව කිමර්තම් भවේද ඉතිචේත් තියදා ධ්‍යත්ව අපවාගහ. स्मम हि दृष्टम इदं शब्दः त्यदादिगणे अस्ति अह इति सूत्रेण सर्वा सर्वेषु विभक्ति प्रत्ययेषु परेषु आकारः अंतादेशः विधीयते मकारस्य स्थाने यदि इदं सूत्रं नास्ति इदमो महा इति सूत्रं नास्ति चेत् त्यदादीनाम अह इत्यनेन मकारस्य स्थाने आकारादेशः भवति

सौ इति दीयते त्यदादि अत्व अपवादः त्यदादी इत्यनेन विहितस्य अकारस्य अयं मकारादेशः अपवादः इत्यर्थः अन्यदपि सूत्रमस्ति इदोय् पुंसि इति तत्रैव सप्तमाध्याये द्वितीयपादे शतोत्तरम् एकादशं सूत्रम् इदः इति षष्ठ्यन्तम् ऐ इति प्रथमान्तं पुंसि इति सप्तमी सौ इति अनुवर्तते इदमः इत्यपि अनुवर्तते अङ्गाधिकारः अस्ति इदमः इदः इत्युक्ते किम् इदम् इति शब्दे यः इद् इति भागः अस्ति ईद् इत्यस्य षष्ठ्यन्तं भवति इदः इति अतः इदम् इत्यत्र यः इ इति भागः तस्य अय् इति आदेशः भवति द इद् पार्ट् आफ् इदम् इकारदकारसमुदायः तस्य स्थाने अय् अकारयकारसमुदायः आदेशः भवति कदा भवति पुल्लिङ्गे सुप्रत्यये परे अतः इदम् इत्यत्र इद् इत्यस्य स्थाने अय् इति भवति अम् इति तत्रैव अस्ति अयं स इति भवति प्रक्रियां पश्यामः इदं शब्दात् सुप्रत्यये आदौ इदमोमः इत्यनेन मकारस्य मकारः भवति इदोय्पुंसि इत्यनेन इद् इत्यस्य स्थाने अय् इत्यादेशः भवति तदा अयं स इत्यस्ति हल्याभ्यो दीर्घा सुचिस्य प्रक्तम हल इत्यनेन सकारस्य लोपे आयम इति रूपम सिद्ध्यति प्रथमा विभक्तौ एकवचने आयम त्यदाद्यत्वे अग्रिम रूपे अर्थात औ प्रत्यये अत्र त्यदादीना महा इत्यनेन अकारादेशः भवति इदमो महा इति सुप्रत्यये एव ಅನ್ಯು ಪ್ರತ್ಯಯು ಅ್ಯದೀನಾ ಅಂಭತಿ ಅತ ಅಂತ್ಯ ಮಕಾರನೆ ಅಕಾರಾದೇಶ ಇದ ಅ ಔ ಇಸ್ತಿ ಇದ ಅಕಾರ್ಯ ಅಕಾರೆ ಪರೇ ಅಕಸವರ್ಣೆ ದೀರ್ಘರ್ಣದೀರ್ಘೆ ಪ್ರಾಪ್ತ ಪರೂಪವಿಧಾಯಕ ಸೂತ್ರ ಅಸ್ತಿತ್ कृते इत्यर्थः तदानी नाम इत्यनेन अकारादेशे कृते अग्रिमं सूत्रं प्रस्तूयते अतो गुणे षष्ठाध्याये प्रथमपादे सप्तनवतितमम् इदं सूत्रम् अस्माभिः गतभागे यः अष्टाध्यायी भागः अधीतः इको एणसि इत्यारभ्य तत्रैव अतो गुणे इत्यपि दृष्टम् अतः इति पञ्चम्यन्तं गुणे इति सप्तम्यन्तम् अपदान्तात् इत्यनुवर्तते पररूपम् एङि पररूपम् इत्यतः पररूपम् इत्यनुवर्तते संहिताधिकारः अस्ति एकः पूर्वपरयोः इत्यधिकारः अस्ति अतः एकादेशः भवति पररूपम् एकादेशः भवति पररूपसन्धिविधायकेषु सूत्रेषु इदमपि अन्यतमम् अतो गुणे इति संधि किम संप्रक नीयते चेत त्रपदात कि चे, ज्ञात पदम किबंत तत्र तुप प्रत्ये इत्यादि सर्वस्थ ज्ञातव तद्ना पदम कि अपदम कि अदात कुछ इत्याद्स्म जिस सूत्र से सर्वाण्यप उदाहरण प्रक्रिया दिशा भवन्ति अर्थात् एकस्य पदस्य निष्पत्तौ एव उदाहरणानि लभ्यन्ते भिन्नं भिन्नं पदमस्ति चेत् इदं सूत्रं नैव प्रवर्तते अत एव तत्र अदत्वा अस्मिन् प्रसङ्गे इदं सूत्रं ददाति वरदराजः विधिसूत्रमस्ति पररूपविधायकम् इदं सूत्रम् अपदान्ते ह्रस्वः अकारः अतः अत् इति तपरकरणमस्ति तपरस्त तत्कालस्य अतः ह्रस्वः अकारः पदांते नास्ति चेत् गुणे परतः गुणः नामकः अदेन गुणः अकारः एकारः ओकारश्च गुणसंयकः तस्मिन् परे उभयोः पररूपं एकादेशः भवति इति सूत्रार्थः फलते अत्र अकारस्य अकारे परे अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घे प्राप्ते तस्य अपवादः भवति इदं पररूपम् पुरस्तादपवादस्य इदम् उदाहरणं भवति अपवादसूत्रमस्ति अकस्सवर्णे दीर्घः इति अनन्तरमस्ति अकस्सवर्णे दीर्घः इस् हण्ड्रेड् अण्ड् वन् दिस् इस् नैन्टि सेवेन्

ओनली टू ह्रस्व अकार फॉलोड बै ह्रस्व अकार एकार और ओकार एंड अपदांत अपदांते एव अस्य प्रवृत्ति अतः इदम अपवाद सूत्रम भवति सामान्य उदाहरणानि पश्यामः पठ अंति तिंगंत प्रकरणे पठति पठ अति तत्र पठ इति धातुः अ इति विकरण ती इति प्रत्यय पठ ती एवम बहुवचने यदा पशा पठ अस्ती तत्य भाग अति धा विक प्रत्यय तो योजन पठ अकार अकार किंतु अत्र इति रूपम न भवति पररूपे कृते पठन्ति उभयोः अकारयोः स्थाने पररूपम

वंदे इति भवति ओकारस्य उदाहरणं नास्ति अत्र कुत्रापि प्रत्यये ओकारः न भवति अपदान्ते ह्रस्वाकारात परस्य ओकारस्य उदाहरणं नास्ति अकारे परे अकारः एकारे परे एकारः एकादेशः एका एव भवति इदं तो तिङ्न्ते उदाहरणं स्मकमिदानीं सुबन्ते आ इद अ इति स्थिते तत्र पररूपे कृते इद इत्येव भवति अन्यरपि सूत्रं तत्र प्रवर्तते दश्च इति सप्तमाध्याये द्वितीयपादे शतोत्तरं नवमं इदं सूत्रं दह इति षष्ठी च इत्यव्ययम् महा इति अनुवर्तते इदमो महा इत्यतः इदमह महा इति उभयम् अनुवर्तते विभक्तौ अंगाधिकार हाँ स्थित इदम हा दह दहा दहा नामत दकारस्य इदम शब्दे यहाँ दकार हाँ तस्य स्थाने परत। मकारादेश हाँ भावति विभक्तवू विभक्ति प्रत्येय परे इति सूत्रार्था मकारादेश विधायिकम इदम विधि सूत्रमस्ति इदम शब्दस्य विभक्ति प्रत्येय परे दकारस्य स्थाने मकार अतः इ म इति भवति तत्र वस्तुतः प्रक्रियां पश्यामः चेत् इदम् औ इत्यस्ति आदौ त्यदादीनामः इत्यनेन अकारः अन्तादेशः भवति इद अ औ त्यदादीनामः इत्यस्मिन् कृते झटिति तत्र उभयोः हो, अकारयोः हो, पररूपं भवति अतो गुणे इति इद औ इति भवति इदानीम् अयम् इदं शब्दः एव एकदेशविकृतम् अनन्यवत् अयमपि इदं शब्दः तत्र भेदः नास्ति तत्र दकारस्य स्थाने मकारादेशः भवति दश्च इति सूत्रेण इम औ इति भवति वृद्धिरेचि इति वृद्धौ कृतायाम् इमौ अयम् इमौ इति द्विवचने रूपम् इमे इदं जस् प्रत्ययः तदानीं नाम इति अकारः तत्रातो गुणे इति पररूपम् इद अस् सर्वेषु प्रत्ययेषु सुप्रत्ययं विहाय सर्वत्रापि प्रक्रियायाम् आदौ इदं सूत्रद्वयं भवति अतः इद इति प्रातिपदिकं सिद्ध्यति इदानीम् इद अस् इत्यत्र अदन्तं सर्वनामसम्यकम् अङ्गमस्ति ಜಸಶಿ ಇತ್ಯನೇನ ಶಿ ಆಶ ಭವತಿ. ಇದ ಇ ದಶ್ಚ ಇತ್ಯನೇನ ದಕಾರಸ್ಯ ಅದೌ ದಶ್ಚ ಮಕಾರಾಶ ಅರ್ ಶಕ್ಯತೆ ಶಿ ಆದೇಶ ಅರ್ ಶಕ್ಯತೆ ಭೇದ ನಮ ಇ ಆಗುಣ ಇನೆಯ ಗುಣೆ ಕೃತೆ ಇಪ अयम् इमौ इमे त्यदादेः सम्बोधनं नास्ति इति उत्सर्गः त त्यदादि त्यद् तद् यद् एतद् इदम् अदस् एकद्वि युष्मद् अस्मद् भवतु किम् एतेषां सर्वेषामपि शब्दानां सम्बोधनं नास्ति सम्बोधने प्रयोगः नास्ति इति सामान्यनियमः अत्र किमपि सूत्रं नास्ति

द्वितीया विभक्ति यदा पश्यामः अम् प्रत्यये तदाद्यत्वे पररूपे कृते इदं अम् इत्यस्ति दश्च इति मकारादेशः अमिपूर्वः इति पूर्वरूपं भवति इमम् इति रूपम् इमौ इति समानं यथा प्रथमा विभक्ति तथा शस् प्रत्यये इदं अस इति भवति दश्च इत्यनेन दकारस्य स्थाने मकारः इमा ಇತ್ಯನೇನ ಪೂರ್ವಸವರ್ಣೆಯ ಪೂರ್ವಸವರ್ಣದೀರ್ಘೆ ಕೃತೆ ಇಮಾ ತಸ್ಮ್ ಛಸೋನ ಪುಂಸಿ ಇತ್ಯನೇನ ಸಕಾರನೆ ನಕಾರೌ ಅಸ್ ಪಾಠೆ ಅಸ್ಮ್ ಶಬ್ದ प्रथमा द्वितीया विभक्त्यन्तरूपाणि दृष्टानि सुप्रत्यये इदमो महा इति मत्स्यमः भवति इदोय् पुंसि इत्यनेन इद् इत्यस्य स्थाने अय् इति आदेशः भवति अतः अयम् इति रूपं सिद्ध्यति औ जस् अम् औस् पञ्चसु अपि प्रत्ययेषु परेषु ಆದೌತ್ಯ ಮಕಾರ ಅಕಾರಾಶ ಅಥಗುಣೆ ಇರೂಪಾತಿಪದ್ನಾರಕಾರೆ ಕೃತೆ ಇಮ್ ಇಮ ಔ ಇಮೌ ಇಮ ಜಸ್ ತೀ ಆದೇಶ ಇಮ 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 ಔ ಇಮೌ ಇಮ ಅಸ್ पूर्वसवर्णदीर्घः नकारादेशः इमान् इमौ इमे इमम् इमौ इमान् सर्वत्रापि समानरीत्या रूपाणि भवन्ति मूलं पठामः इदमो मह सौ त्यदाद्यत्वापवादः पुंसि इदमः इदः अय् सौ पुंसि अयं त्यदाद्यत्वे अतो गुणे अपदान्तादतः गुणे पररूपमेकादेशः दश्च इदमो दस्य महः स्याद्विभक्तौ इमे त्यदादेः सम्बोधनं नास्तीत्युत्सर्गः अग्रिमपाठे वयम् इदं शब्दस्य अन्यासु विभक्तिषु रूपाणि कथं सिद्ध्यन्ति इति पश्यामः येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नम् व्याकरणं प्रोक्तम् तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम् नत्वा सरस्वतीं देवीं शुद्धाङ्गुण्याङ्करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्